त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयैरयमेष्यति सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक् परमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवत्सु वरो श्रीगणादीन् पूर्वमुच्चार्य वरुणादीन् तदनन्तरम् अनुस्वारः परतम् अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वरस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुंहिताः सन्धिः सैषा गणेश विद्या गणक ऋषिः निचुद्गायत्रेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मंगलदेवताभ्यो नमः। मंगलनीराजनार्थे शुद्धाचमनीयं समर्पयामि। सर्वेभ्यो देवताभ्यो नमः। मंगलनीराजनार्थे शुद्धा। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। मंत्रपुष्पाञ्जलि क्षमापण नमस्कारां पुनः पूजां चित्रमाच्छादयामि चामराभ्यां बीजयामि गीतं श्रावयामि नृत्यं दर्शयामि आन्दोलिकाम् अश्वान्नारोहयामि गजान्नारोहयामि समस्तराजोपचार देवोपचार भक्तोपचार मन्त्रोपचार पूजां समर्पयामि। यस्य स्मृत्या जनामुक्तार्पपूजा क्रियादिशनूनं सम्पूर्णतां याति सद्योबन्धमुच्यते। मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपयत्पूजितं मया देव परिपूर्णमनेनः ध्यानावनाय षोडशोपचारमाग्रापजां प्रत्यक्षदीपं दर्शयामि। नैवेद्यम् ॐ भूर्भुवस्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य सत्यं त्वरितेन परशिञ्चामृतमृतवसरेः महाकाल महासरस्वती महालक्ष्मी गौरी देवता प्रीत्यर्थं कथलेपलमहानिवेदनम् ॐ प्राणाय स्वपानाय संज्ञानाय स्वधानाय समानाय संब्रह्मण्ये स्वाहा। मध्ये मध्ये वृकपान उत्तरहस्त मुखत प्रक्षालनं समर्पयामि। मङ्गलमहानीराजनम् भोगे बलश्च कर्पूरैर्नागवल्लितरेर्तं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम्। ताम्बूलचरणानन्तरे शुद्धाचमनीयं समर्पयामि। ओम नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियतां प्रणतां स्मतां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। అందరూ నమస్కారం చేసుకోండి, హారతి తీసుకోండమ్మా। ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్నే చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్। కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దోక్పశ్యేన మృడయాన స్వస్తి।